मध्यमाः पीतराः सोम्यासाः आसुञ्ज ईयुरावृकारेतद्न्यास्ते नो वन्तु पीतरो हवेखो अङ्गिरासो नः पीतरो अथर्वाणो भृगवः सोम्यासः तेखां वयग्गो सुमातौ जदनीयानामपि भद्रे सौ मानसे स्याम जेनाः पूर्वे पीतराः सोम्यासो नो हिरे सोमापीथं वासिष्ठाः तेभिर्जमाः सग्गो रारानो हवे गुख्युषन्नो षद्भिः परातिका मामत्तु त्वग्गो सोमपराचिकितो मानीखा त्वग्गो राजिष्ठा मानूने खीपन्थां मा तव पराणीति पितारो न इन्दो देवे नामा भजन्ता धीराः त्वया हीनाः पीतराः सोमपूर्वे कर्माणि चक्रुः पावमाना धीराः वन्नवन्नवातः पारिधीरापोर्नुभिरे भेरश्वैर्माघवा भवानाः त्वग्गो सोमा पितृभिः साम्पिदानो नुद्या तस्मै त इन्दो हविखाभिधे मब्बायग्स्यामापतायो रायीणां मा वरेहि खदाः पितार उत्यर्बागिमावो हव्या चक्रे मा जोखथवा त आगता वसा शन्ता मे नाथानाः शञ्जोरपो दधात आहं वित्रेन्सु वितरा सेना पातां च विकरामाणां च भीषणो बारे हि खादो जे स्वाधाया सूतस्या भजन्ता पित्वस्त इहा गामिष्ठाः उपाहूताः पितारः सोम्या